सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। ॐ सर्वाभ्यो नमो नमः। अस्यां कक्षायां वयं अद्य अस्य ग्रन्थविशेषस्य स्वाध्यायं कुर्मः। स्वाध्यायं प्रारम्भयामः। योगवासिष्ठ इति नाम्ना अयं ग्रन्थः। सम्यक्। अयं ग्रन्थः श्रीमद्वाल्मीकि महर्षिणा प्रणीतः वर्तते। केन प्रणीतः? श्रीमद्वाल्मीकि महर्षिणा प्रणीतः। अत्र ग्रन्थे विशेषतः उपदेशानां संग्रहः वर्तते। यदा वयं स्वाध्यायं कुर्मः तदा क्रमेण वयं ज्ञास्यामः एव केषाम् उपदेशानां, केन उपदेशाः कृताः, केन उपदेशाः गृहीताः इति सर्वमत्र वर्णितं वर्तते। तद्वयम् अग्रे शनैः शनैः क्रमेण द्रक्ष्यामः एव। वस्तुतः इयं कक्षा अस्माकं कस्य विषयस्य कक्षा वर्तते? कस्य विषयस्य? संस्कृतसम्भाषणस्य कक्षा वर्तते। संस्कृतसम्भाषणं वयं शिक्षामहे अत्र। परं नियममाध्यमेन अथवा व्याकरणमाध्यमेन तत्र प्राधान्यं न भविष्यति शिक्षणस्य। ग्रन्थस्य स्वाध्यायमाध्यमेन वयम् इदानीं शिक्षामहे। सम्यक्। वयं श्लोकानां पाठमपि कुर्मः। तेन वयम् एवमपि ज्ञास्यामः यत् संस्कृतभाषायाम् अस्माभिः कश्चित् भावस्य प्राकट्यं करणीयं भवति यदा, तदा तत्र कीदृशं वाक्यं भवेत्, वाक्यरचना कीदृशी स्यात् इति शनैः शनैः अस्माकं बोधो भविष्यति। प्राकृतिकरूपेण यदा संस्कृतसम्भाषणं क्रियते तदा वाक्यशैली कीदृशी भवति इति ज्ञानं भविष्यति। अन्यथा तु वयम् अनुवादमात्रं कुर्मः, तत्र वाक्यरचना किञ्चित् भिन्ना एव भवति। परं यदा वयं ग्रन्थानां स्वाध्यायं कुर्मः तर्हि संस्कृतस्य या प्रकृतिः वर्तते, संस्कृतभाषायाः या स्वाभाविकता वर्तते, या प्रकृतिः वर्तते, तस्य अनुगमनं भवति, तस्य अस्माकं ज्ञानं भवति। सम्यक्। तर्हि प्रारम्भयामः। प्रारम्भे तु पुनः सर्वतः पूर्वं तु अत्र मङ्गलाचरणमेव क्रियते। श्रीः यतः सर्वाणि भूतानि प्रतिभान्ति स्थितानि च यत्रैवोपशमं यान्ति तस्मै सत्यात्मने नमः। तस्मै सत्यात्मने नमः। तो सर्वतः श्लोकस्य उच्चारणं कुर्वन्तु मया सह। यतः सर्वाणि भूतानि, अत्र पश्यन्तु, प्रतिभान्ति स्थितानि च, यतः सर्वाणि भूतानि प्रतिभान्ति स्थितानि च यत्रैवोपशमं यान्ति तस्मै सत्यात्मने नमः। यत्रैवोपशमं यान्ति तस्मै सत्यात्मने नमः। अयं प्रथमः श्लोकः वर्तते मङ्गलाचरणरूपेण। अत्र नमस्कारः क्रियते। कस्मै नमस्कारः क्रियते? तर्हि परमात्मने नमस्कारः क्रियते। तर्हि पश्यन्तु, भवतीभिः सूत्रमेकं स्मृतं स्यात्। नमः इति शब्दस्य योगे का विभक्तिः भवति?
चतुर्थी भवति प्रतिदिनमेव उच्चारयन्ति। ओम श्री परमात्मने नमः, ओम श्री गुरुभ्यो नमः, सर्वेभ्यो नमः। सर्वत्र चतुर्थी विभक्तिः वर्तते। पुनः एषा चतुर्थी विभक्ति केन सूत्रेण विहिता भवति? नमः स्वस्ति स्वाहा स्वधालं वषड्योगाच्। अपि च एषा कारक विभक्तिः अथवा उपपद विभक्तिः? कारक विभक्ति एषा अथवा उपपद विभक्तिः? उपपद विभक्तिः। का विभक्तिः वर्तते? उपपद विभक्ति ते तस्य को अभिप्रायः? प्रतिभे ज्ञायते? उपपद विभक्ति का भवति? बैठे बैठे बताइए, उपविश्य एव वदतु। कस् पश्यन्तु, उपपदस्य शब्दस्य को अर्थः? पदस्य समीपम् उपपदम्। एवमेव तु वर्तते। उपकुम्भम्, उपकुम्भम् इति पठ्यते युष्माभिः। कुम्भस्य समीपम् उपकुम्भम् एवं क्रियते। तथैव पदस्य समीपम् उपपदम्, अर्थात कस्यचित् पदविशेषस्य शब्दविशेषस्य सान्निध्येन या विभक्तिः क्रियते सा विभक्तिः का भवति? उपपद विभक्ति। पुनः नमः स्वस्ति स्वाहा स्वधालं वषड्योगाच्। अस्मिन् सूत्रे कारकस्तु किमपि न वर्तते। एवं तो नोच्यते अस्मिन् कारके एषा विभक्ति। एवम् उच्यते नमः इति पदस्य योगे चतुर्थी विभक्ति भवति। स्वाहा इति पदस्य योगे चतुर्थी विभक्ति भवति। स्वधा इति पदस्य योगे चतुर्थी विभक्ति। अलम् इति पदस्य योगे चतुर्थी विभक्ति। वषट् इति पदस्य योगे नमः स्वस्ति स्वाहा स्वधालं वषड्योगाच्। नमः स्वस्ति स्वाहा स्वधा अपि च अलम् अपि च वषट् इत्येतेषां शब्दानां यत्र प्रयोगो वर्तते, इत्येतेषां पदानां यत्र प्रयोगो वर्तते। पुनः तेषां पदानां प्रयोगे सति यदि अन्यत् पदं वर्तते, तत्र सम्बद्धमानं पदं वर्तते, तस्मिन् पदे का विभक्ति भवति? चतुर्थी। यथा अग्नये नमः, प्रतिदिनम् उच्चारयन्ति भवत्यः। अग्नये नमः अथवा अग्नये स्वाहा, सोमाय स्वाहा। तर्हि स्वाहा इत्येतस्य योगः केन सह वर्तते? अग्निना सह वर्तते। इति कृत्वा अग्निपदे पुनः चतुर्थी विभक्ति भवति। अग्निशब्दे पुनः चतुर्थी विभक्ति भवति। तथैव अत्र परमात्मने नमस्कारः क्रियते, सम्यक्। इति कृत्वा तत्र चतुर्थी विभक्तेः प्रयोगः ज्ञातम्। ये प्रथम मंगलाचरण का श्लोक है, ठीक है। मंगलाचरण का मतलब होता है कि हम जब कोई भी कार्य करते हैं तो उसके प्रारंभ में हम सभी शक्तियों के जो स्रोत हैं, सभी विद्याओं के जो स्रोत हैं, सभी सत्य विद्याएं जिनसे प्रकट होती है, उन भगवान जी को नमस्कार करते हैं, है ना। तो महर्षि वाल्मीकि जी ने ये योग वाशिष्ठ ग्रंथ, इसमें 36,000 श्लोक हैं। कितने? तो ग्रंथ के प्रारंभ में मंगलाचरण कर रहे हैं, तो उसमें सर्व 3 श्लोक हैं मंगलाचरण के। मंगलाचरणस्य अत्र 3 श्लोकाः वर्तन्ते। तत्र प्रथमः श्लोकः अयं वर्तते, सम्यक्। अस्मिन् श्लोके परमात्मने नमः विधीयते। तत्र पश्यन्तु, अन्ते पश्यन्तु, तस्मै सत्यात्मने नमः। तस्मै इति चतुर्थी विभक्ति वर्तते, सत्यात्मने इत्यपि चतुर्थी विभक्ति वर्तते। नमः इति अव्ययपदम्। नमः इति श्लोकस्य सर्वाणि पदानि अत्र अस्माकं समक्षं वर्तन्ते। तत्र विभक्तिवचनानि कानि सन्ति इति सर्वतः प्राक् पश्यन्तु। यतः इति वदन्तु। यतः इति अव्ययपदम्। यतः इति केन सूत्रेण? तदितश्चा सर्वविभक्तिः। पठितं? तदितश्चा कः प्रत्ययः वर्तते यतः अस्मिन् पदे? प्रातिपदिकं किं, प्रत्ययः किमिति ज्ञायते? न ज्ञायते?
तर्हि लिखन्तु अपि युष्माभिः एका सञ्चिका पूर्वं कृता आसीत् संस्कृतसम्भाषणस्य, सा एव सञ्चिका श्वः प्रभृति आनेतव्या। अस्तु, तत्र सञ्चिकायामेव सर्वं युष्माभिः लेखनीयं वर्तते। अत्र कापि बोधिष्यति, प्रातिपदिकं किमस्ति? यतः इति पदे सर्वनाम संज्ञकं प्रातिपदिकम् एकं वर्तते, यद् वर्तते। रूपाणि भवन्ति यत् ये यानि अथवा पुल्लिङ्गे यः यौ ये। सम्यक्। यदिति प्रातिपदिकम्, अपि च प्रत्ययः कः? पञ्चम्यास्तसिल्। को अस्ति सूत्रमेतत्? पंचमोऽध्याये तृतीये पादे प्रथम पंक्तौ। अष्टाध्यायी अपि आनेतव्या। अस्तु। यतः अव्ययपदं वर्तते। यदिति प्रातिपदिकं, तसिल् इति प्रत्ययः। यतः, यतः माने जिससे। यतः माने क्या हो गया? जिससे। सर्वाणि भूतानि, सर्वाणि इति प्रथमा बहुवचनान्तं पदं। सर्वं सर्वे सर्वाणि, तथैव भूतानि अपि प्रथमा बहुवचनान्तं पदं। भूतं भूते भूतानि, सर्वाणि भूतानि। यतः, यस्माद्, यतः अर्थात यस्मात् सर्वाणि विश्वानि भूतानि। भूतानि अर्थात प्राणिनः। भूत मतलब वो वाले भूत नहीं जो किसी के ऊपर चढ़ जाते हैं। कौन से भूत माने? प्राणी। जिनसे सारे के सारे प्राणी प्रतिभान्ति स्थितानि च। प्रतिभान्ति, प्रतिभान्ति अर्थात प्रकटीभवन्ति। जिनसे सारे प्राणी उत्पन्न होते हैं, प्रकट होते हैं। स्थितानि च, और फिर अपने जीवन स्थिति को प्राप्त होते हैं। प्रकट होना, उत्पन्न होना एक बात है, और फिर उत्पन्न होकर के जीवन बने रहना, स्थिति बने रहना, ये भी एक बात है ना। तो जिनसे सारा संसार, जिनसे सारे प्राणी उत्पन्न होते हैं और स्थितानि च, जीवन को प्राप्त करते हैं, जीवनं प्राप्नुवन्ति। यत्रैव उपशमं यान्ति। पुनः यत्र इति, अस्तु पश्यन्तु, प्रतिभान्ति इति किं वर्तते? प्रति इति तु अव्ययपदं, यतः उपसर्गानाम् अव्ययत्वं भवति। भवत्यः सर्वं विस्मृतवत्यः इति प्रतीयते। प्रति इति किमस्ति अत्र? अव्ययपदं। कथं? यतः प्रति इति उपसर्गः वर्तते। ये च उपसर्गाः सन्ति तेषां निपातसंज्ञा अपि वर्तते। वर्तते? यतः निपाताधिकारे एव उपसर्गाणां गणनं कृतम् इति कृत्वा निपातसंज्ञा अपि वर्तते। अपि च येषां निपातत्वं भवति तेषाम् अव्ययत्वम् अपि भवति। केन सूत्रेण? सरादिनिपातम् अव्ययम्। केन सूत्रेण भवति? सरादिनिपातम् अव्ययम्। तर्हि प्रति इति तु अव्ययम्। भान्ति इति क्रियापदं। भादीप्तौ इति धातु वर्तते धातुपाठे, तस्य इदं रूपं वर्तते भान्ति। स्थितानि इति तु प्रथमा बहुवचनान्तं स्थितं, स्थिते स्थितानि। च इति अव्ययपदम्। कथं? चादयो सत्त्वे इत्यनेन निपातसंज्ञा, पुनः निपातसंज्ञायां सत्यां पुनः सरादिनिपातम् अव्ययम् इत्यनेन सूत्रेण अव्ययत्वम्। यत्र, अग्रे अस्ति यत्र। यत्र इति एतदपि अव्ययपदं। तद्धितश्च सर्वविभक्तिः। प्रातिपदिकं किं? यद्। प्रत्ययः त्रल्, सप्तम्यास् त्रल्। यत्र इति अव्ययपदम्। एव, अग्रिमं पदं किमस्ति? एव। एव इति अव्ययपदम्। उपशमम्, उपशमं यान्ति। उपशमं यान्ति अर्थात लयं यान्ति, जिसमें जाकर के फिर से विलीन हो जाते। भगवान जी से ही सारे प्राणी अप्राणी रूप जगत प्रकट होता है, उन्हीं में स्थित रहता है, और फिर अंत में प्रलय काल में उन्हीं में लीन हो जाता है। तो
मंगलाचरण करते हुए भगवान जी के इस स्वरूप को स्मरण कर रहे हैं महर्षि वाल्मीकि जी। यतः सर्वाणि भूतानि प्रतिभान्ति स्थितानि च यत्रैव उपशमं यान्ति। यान्ति अर्थात प्राप्नुवन्ति। या प्रापणे धातु वर्तते युष्माकं याति यातः यान्ति, भाति भातः भान्ति, तो यान्ति। तस्मै सत्यात्मने नमः। तस्मै उनके लिए, तस्मै अर्थात उनके लिए, सत्यात्मने नमः। सत्य स्वरूप है जिनका, आत्मा अर्थात स्वरूप, सत्य ही स्वरूप है जिनका। बहुव्रीहि समासः कुर्वन्तु विग्रहं श्रावयन्तु कथं भविष्यति। सत्यमेव आत्मा यस्य स सत्यात्मा तस्मै सत्यात्मने। वदन्तु इदानीं सत्यमेव एव इति युष्माकम् उपरि वर्तते। भवत्यः वदन्ति न वा वदन्ति, अन्यथा न वदन्ति पुनरपि पुनरपि सम्यक्। सत्यम आत्मा यस्य स सत्यात्मा तस्मै सत्यात्मने। वदन्तु पुनरपि एकवारं। तस्मै सत्य ही आत्मा है जिनका, ऐसे सत्य स्वरूप भगवान, ठीक है, उनके लिए नमः। नमः अर्थात नमस्कार। पुनरपि एकदा श्लोकम् उच्चारणीयम्। यतः सर्वाणि भूतानि यत्रैवोपशमं यान्ति तस्मै सत्यात्मने नमः। पुनः अस्माद् श्लोकाद् वयं संस्कृत संभाषणं कथं कर्तुमर्हामः। संस्कृत संभाषणे कः योगः अस्य श्लोकस्य। यथा मया वक्तव्यम अस्ति, आपके लिए नमस्कार हो, ठीक है, मुझे बोलना है आपको कि आपको नमस्कार हो, तो फिर कैसे बोलेंगे। जैसे यहाँ नमः के योग में चतुर्थी हुई ना, तस्मै सत्यात्मने नमः, तो वैसे ही हमें भी चतुर्थी करनी है फिर हमारे सामने जो भी खड़े हैं उनके लिए, ठीक है। तो आपको परस्पर बोलना है, बहनों को बोलना है, तो फिर क्या शब्द होता है उसके लिए। मूल भवती, मूल शब्द क्या होता है, तो उसका चतुर्थी में रूप क्या होता है, भवत्यई, ठीक है। भवत्यई नमः, क्या बोलेंगे, भवत्यई नमः। और सामने कोई भ्राता जी हो, उनको बोलना हो तो भवते नमः। भवत शब्दस्य चतुर्थ्यां रूपं किं वर्तते, भवते नमः, ठीक है। और मान लो बहुत सारी बहनें हो सामने, तो फिर क्या बोलोगे, भवतीभ्यः नमः, भवतीभ्यः नमः। और बहुत सारे भैया हो तो भवद्भ्यः नमः। हाँ, रूपाणि अवश्यं युष्माभिः स्मर्तव्यानि सन्ति। यदि रूपाणि न स्मर्यन्ते तर्हि संस्कृत संभाषणं न कर्तुं पारयन्ति। सम्यक्, पुनरपि एकदा आवृत्तिं कुर्मः। यदि एका बालिका भवति तस्यै वयं नमः कर्तुम् इच्छामः, तर्हि किं वक्तव्यं, भवत्यै नमः, प्रतिभे भवत्यै नमः। यदि च बह्व्यः बालिकाः वर्तन्ते तर्हि किं वक्तव्यं भविष्यति, भवतीभ्यः नमः। यदि एकः बालकः तस्मै नमः विधेयः तर्हि किं वक्तव्यं, भवते नमः, किं, भवते नमः। यदि च बहवः बालकाः वर्तन्ते तर्हि भवद्भ्यः नमः। यदि मया एवं वक्तव्यमस्ति, सभी को नमस्कार हो, आप सभी को नमस्कार हो, तर्हि सम्यक् वदतु, भवद्भ्यः सर्वेभ्यो नमः, भवद्भ्यः सर्वेभ्यः नमः। संधियुक्तं न करोमि इदानीं, पश्चात् कारयामि। भवद्भ्यः सर्वेभ्यः नमः, ठीक है। और यदि हमें बोलना हो गुरुजी के लिए नमस्कार हो, गुरवे नमः, अथवा बहुवचने गुरुभ्यो
नमः। देवता के लिए नमस्कार हो, देवेभ्यो नमः इति सम्यक् अस्ति। यदि देवता शब्दस्य एव उपयोगः कर्तव्यः तर्हि देवतायै नमः, देवतायै नमः, देवताभ्यः नमः इत्येवं रूपेण। सम्यक्। अपि च अत्र शब्दद्वयस्य प्रयोगः दृश्यते। एकः शब्दः वर्तते यतः, श्लोकस्य प्रथमपङ्क्तौ प्रथमः एव शब्दः यतः इति वर्तते। यतः शब्दस्य को अभिप्रायः? जिससे, यस्मात्। इस शब्द के दो अर्थ होते हैं। ये कारण बताने के लिए भी प्रयोग किया जाता है, जिससे कि, क्योंकि, ऐसे अर्थ में भी इसका प्रयोग हो जाता है। और सामान्य रूप से यतः, जहां से, जिससे, इसके लिए तो प्रयोग होता ही है। तो मैं हिंदी के एक वाक्य बोलती हूँ, आप अनुवाद करेंगे, है ना। आप जहां से आए हो वहां ही वापस चले जाओ। तत्रैव गच्छतु, यतः आगता तत्रैव गच्छतु। जहां से आए हो, यतः आगता, यदि बालिका अस्ति, यदि बालकः वर्तते तर्हि यतः आगतः तत्रैव गच्छतु। अपि च यत्र, यत्र अर्थात जहां, यत्र सर्वे सन्ति तत्रैव गच्छतु। कोई आपको पूछता है मया क्व गन्तव्यं, मया कुत्र गन्तव्यम् इदानीं, तर्हि भवत्यः वदन्ति जहां सब है वहीं पर जाओ। तर्हि कथं वक्तव्यम्? हाँ, तो थोड़ा सा ऐसे प्रयोग कर सकते हैं यतः शब्द का और यत्र का, क्योंकि इनका प्रयोग बहुत सरल है, क्योंकि ये बदलते नहीं है, इनके रूप नहीं बदलते ना, तो आपको अधिक याद करने की आवश्यकता नहीं है। वैसे के वैसे ही रूप रहते हैं, अव्ययपद है, ठीक है ना, अव्ययपद है। तो यतः, यस्मात् जहां भी आपको बोलना होता है, अथवा यस्याः बोलना होता है स्त्रीलिंग में, वहां पे आप यस्मात् के स्थान पर, यस्याः के स्थान पर क्या प्रयोग कर सकते हैं? यतः, ठीक है। और जहां आपको यस्मिन, यस्याम इन विभक्तियों का प्रयोग करना होता है, उसके स्थान पे आप क्या प्रयोग कर सकते हैं? यत्र, ठीक है। यत्र के दोनों अर्थ होते हैं, यस्मिन देशे भी और यस्मिन काले भी, ठीक। तो ये थोड़ा सा हमने नमः शब्द का प्रयोग देखा और यत्र यतः शब्द का प्रयोग देखा। अब 1 मिनट में जो है वो आप में से एक आकर के अपना थोड़ा सा आत्म परिचय संस्कृतेन वक्तव्यम् अस्ति। संस्कृतेन यदि कश्चित् किमपि पृच्छति तर्हि कथं वदन्ति भवत्यः? उत्तिष्ठतु, एका भवति। अपि च नक्ष महोदय अत्र आगत्य एका प्रश्नं करोतु, द्वितीया उत्तरं दास्यति। अत्र आगच्छतु शीघ्रं समक्षम्। साक्षी महोदय भवती पृच्छतु किं नाम अस्ति, किं पितुः नाम, किं मातुः नाम, किं पितृवर्यः किं कार्यं करोति, भवती क्व पठति, कस्यां कक्षायां पठति, भवत्यै किं किं रोचते, एवं प्रश्नं करोतु, एषा उत्तरं दास्यति। भवती कस्माद् प्रान्ततः, अभी बोला ना जहां से, यस्माद्, यतः, ऐसे ही कस्माद्, भवती कस्माद् प्रान्ततः आगता। अहं जम्मू कश्मीर प्रान्ततः आगता अस्मि। बालिका अस्ति भवती, तर्हि आगता अस्मि। भवती क्व पठति, क्व अर्थात कुत्र, कस्मिन् गुरुकुले पठति, कस्मिन् विद्यालये पठति, अयं प्रश्नः। तर्हि अहं पतञ्जलि गुरुकुले पठामि।
भवत्याः प्रियविषयाः के सन्ति, अथवा भवत्यै पठने किं किं रोचते। मह्यं सर्वेपि विषयाः रुच्यन्ते। सम्यक्। अस्तु, उपविशन्तु। एवं रूपेण भवतीभिः संस्कृतसम्भाषणं कर्तव्यं, किञ्चित् किञ्चित् प्रारम्भणीयम्। अद्य प्रभृतिरेव, पुरातनाः तु अद्य प्रभृतिरेव प्रारम्भयन्तु। युष्माकं कृते एतत् अत्र अस्माकं गुरुकुलस्य अयं नियमः वर्तते। एकस्मिन् दिने भवत्यः संस्कृतसम्भाषणं करिष्यन्ति, एकस्मिन् दिने आङ्ग्लसम्भाषणं करिष्यन्ति। पुनः अद्य युष्माकं कः दिवसः वर्तते? संस्कृतसम्भाषणस्य दिवसः वर्तते। यदा भवत्यः वदिष्यन्ति, पुनः ये नवीनाः बालकाः आगताः अथवा याः लघ्यः बालिकाः, ताः स्वयमेव श्रुत्वा अपि च भवतीः दृष्ट्वा संस्कृतसम्भाषणं ते करिष्यन्ति। सम्यक् इति कृत्वा युष्माभिः विशेषतया ध्यानेन आदिवसं संस्कृतसम्भाषणमेव कर्तव्यम्। भवत्यः अपि इच्छन्ति यत् संस्कृतसम्भाषणे कौशलं स्यात् युष्माकं, तर्हि सङ्कल्पपूर्वकम् एतत् कार्यं करणीयम्। अस्तु, भवत्यः जानन्ति अथवा न्यूनं जानन्ति, न जानन्ति, पुनरपि एतादृशः एव प्रयासः, यद् एकमपि शब्दं वयम् अपरस्यां कस्याञ्चित् भाषायां न भाषामहे। अस्तु, एतादृशः यत्नः स्यात्। सम्यक्। अस्तु, अद्य अत्रैव विरामं कुर्मः। शान्ति शान्ति शान्तिः। ॐ श्री परमात्मने नमः। ॐ श्री गुरुभ्यो नमः। ॐ सर्वाभ्यो नमः। ॐ नमो नमः।